न रूपमस्येह तथोपलभ्यते। न रूपमस्येह तथोपलभ्यते। न रूपमस्येह तथोपलभ्यते। नान्तो न चादिर्न च सम्प्रतिष्ठा। नान्तो न चादिर्न च सम्प्रतिष्ठा। नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम्। अश्वत्थमेनं सुविरूढमूलम्। अश्वत्थमेनं सुविरूढमूलम्। असङ्गशस्त्रेण दृढेन छित्त्वा। असङ्गशस्त्रेण दृढेन छित्त्वा। असङ्गशस्त्रेण दृढेन छित्त्वा। न रूपमस्येह तथोपलभ्यते। नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम्। असङ्गशस्त्रेण दृढेन छित्त्वा। न रूपमस्येह तथोपलभ्यते। नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम्। असङ्गशस्त्रेण दृढेन छित्त्वा। ततः पदं तत्परिमार्गितव्यम्। ततः पदं तत्परिमार्गितव्यम्। ततः पदं तत्परिमार्गितव्यम्। यस्मिन् गता न निवर्तन्ति भूयः। यस्मिन् गता न निवर्तन्ति भूयः। यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये। तमेव चाद्यं पुरुषं प्रपद्ये। तमेव चाद्यं पुरुषं प्रपद्ये। यतः प्रवृत्तिः प्रसृता पुराणी। यतः प्रवृत्तिः प्रसृता पुराणी। यतः प्रवृत्तिः प्रसृता पुराणी। ततः पदं तत्परिमार्गितव्यम्। यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये। यतः प्रवृत्तिः प्रसृता पुराणी। ततः पदं तत्परिमार्गितव्यम्। यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये। यतः प्रवृत्तिः प्रसृता पुराणी। ॐ तत्सत्। श्रीकृष्णार्पणमस्तु।